अथ 42 सर्गः। यावत्तु निर्यतस्तस्य रजो रूपमदृश्यत नैवेक्ष्वाकुवरस्तावत् सञ्जहारात्मचक्षुषी। यावद्राजा प्रियम् पुत्रम् पश्यत्यत्यन्तधार्मिकम् तावद्यवर्धते वास्य धरण्याम् पुत्रदर्शने। न पश्यति रजोऽप्यस्य यदा रामस्य भूमिपः तदार्तश्च निषण्णश्च पपातधरणीतले। तस्य दक्षिणमन्वागात् कौसल्या बाहुमङ्गना परम् चास्यान्वगात् पार्श्वम् कैकेयी सा सुमध्यमा। तान्नयेन च सम्पन्नो धर्मेण विनयेन च उवाच राजा कैकेयीम् समीक्ष्य व्यथितेन्द्रियः। कैकेयी मामकाङ्गानि मास्प्राक्षीः पापनिश्चये। न हि त्वाम् द्रष्टुमिच्छामि न भार्या न च बान्धवी। ये च त्वामनुजीवन्ति नाहम् तेषान्न ते मम। केवलार्थपराम् हि त्वाम् त्यक्तधर्माम् त्यजाम्यहम्। अगृह्णाम्यच्च मे पाणिमग्निम् पर्यणयम् च यत् अनुजानामि तत्सर्वमस्मिन् लोके परत्र च। भरतश्चेत्प्रतीतः स्याद्राज्यम् प्राप्यैतदव्ययम्। यन्मे सदद्यात् पित्रर्थम् मामाम् तद्दत्तमागमत्। अथ रेणुसमुध्वस्तम् समुत्थाप्य नराधिपम् न्यवर्तत तदा देवी कौसल्या शोककर्षिता। हत्वेव ब्राह्मणम् कामात् स्पृष्ट्वाग्निमिव पाणिना अन्वतप्यत धर्मात्मा पुत्रम् सञ्चिन्त्य राघवम्। निवृत्त्यैव सीदतो रथवर्त्मसु। राज्ञो नातिबभूरूपम् ग्रस्तस्यांशुमतो यथा विललापस दुःखार्तः प्रियम् पुत्रमनुस्मरन्। नगरान्तमनुप्राप्तम् बुद्ध्वा पुत्रमथाब्रवीत् वाहनानाम् च मुख्यानाम् वहतान्तम् ममात्मजम्। पदानि पथि दृश्यन्ते समहात्मा न दृश्यते। यः सुखेनोपधानेषु शेते चन्दनरूषितः वीज्यमानो महार्हाभिस्त्रीभिर्मम सुतोत्तमः। स नूनम् क्वचिदेवाद्य वृक्षमूलमुपाश्रितः काष्ठम् वा यदि वाश्मानमुपधाय शयिष्यते। उत्थास्यति च मेदिन्याः कृपणः पांसु गुण्ठितः विनिश्वसन् प्रस्रवणात् करेणूनामिवर्षभः। द्रक्ष्यन्ति नूनम् पुरुषा दीर्घबाहुम् वनेचराः राममुत्थाय गच्छन्तम् लोकनाथमनाथवत्। सा नूनम् जनकस्येष्टा सुता सुखसदोचिता कण्टकाक्रमणक्लान्ता वनमद्य गमिष्यति। अनभिज्ञावनानाम् सा नूनम् भयमुपैष्यति। स्वपदानर्दितम् श्रुत्वा गम्भीरम् रोमहर्षणम् सकामा भव कैकेयी विधवा राज्यमावसा। न हि तम् पुरुषव्याघ्रम् विना जीवितुमुत्सहे। इत्येवम् विलपन् राजा जनौघेनाभिसंवृतः अपस्नात इवारिष्टम् प्रविवेश गृहोत्तमम्। शून्यचत्वरवेश्मान्ताम् संवृतापणवेदिकाम् क्लान्तदुर्बलदुःखार्ताम् नात्याकीर्णमहापथाम्। तामवेक्ष्य पुरीम् सर्वाम् राममेवानुचिन्तयन् विलपन् प्राविशद्राजा गृहम् सूर्य इवाम्बुदम्। महाह्रदमिवाक्षोभ्यम् सुपर्णेन हृतोरगम् रामेण रहितम् वेश्म वैदेह्या लक्ष्मणेन च। अथ गद्गदशब्दस्तु विलपन् वसुधाधिपः उवाच मृदुमन्दार्थम् वचनम् दीनमस्वरम्। कौसल्याया गृहम् शीघ्रम् राममातुर्नयन्तु माम्। न ह्यन्यत्र ममाश्वासो हृदयस्य भविष्यति इति ब्रुवन्तम् राजानमनयद्वारदर्शिनः। कौसल्याया गृहम् तत्र न्यवेश्यत विनीतवत्। ततस्तत्र प्रविष्टस्य कौसल्याया निवेशनम् अधिरुह्यापि शयनम् बभूव लुलितम् मनः। पुत्रद्वयविहीनम् च स्नुषया च विवर्जितम् अपश्यद्भवनम् राजा नष्टचन्द्रमिवाम्बरम्। तच्च दृष्ट्वा महाराजो भुजमुद्यम्य वीर्यवान्
उच्चैश्वरेण प्राक्रोशद्धारामविजहासिनौ सुखिता बत तम् कालम् जीविष्यन्ति नरोत्तमाः परिष्वजन्तो ये रामम् द्रक्ष्यन्ति पुनरागतम् अथ रात्र्याम् प्रपन्नायाम् कालरात्र्यामिवात्मनः अर्धरात्रे दशरथः कौसल्यामिदमब्रवीत् न त्वाम् पश्यामि कौसल्ये साधु माम् पाणिना स्पृश रामम् मेऽनुगता दृष्टिरद्यापि न निवर्तते तम् राममेवानुविचिन्तयन्तम् समीक्ष्य देवी शयने नरेन्द्रम् उपोपविश्याधिकमार्तरूपा विनिश्वसन्तम् विललापकृच्छ्रम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 42 सर्गः।